श्री गणेशाय नमः। अथ श्री शनि कवच। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडापरिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः। श्रीं तर्जनीभ्यां नमः। शूं मध्यमाभ्यां नमः। शैं अनामिकाभ्यां नमः। शौं कनिष्ठिकाभ्यां नमः। शः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः। श्रीं शिरसे स्वाहा। शूं शिखायै वषट्। शैं कवचाय हों। शौं नेत्रत्रयाय वषट्। शः अस्त्राय फट्। ध्यानम्। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री दशरथकृतं शनि स्तोत्रम्। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमो नीलमयूखाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषगात्राय स्थूलरोमाय वै नमः। नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः। नमः कालाग्निरूपाय कृतान्तक नमोऽस्तुते नमस्ते कोटराक्षाय दुरनिरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तुते सूर्यपुत्र नमस्तेस्तु भास्करे भयदायक अधोदृष्टे नमस्तुभ्यं वपुः श्याम नमोऽस्तुते नमो मन्दगते तुभ्यं निस्त्रिंसाय नमो नमः। तपसा दग्धदेहाय नित्ययोगरताय च नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च पशुपक्षी सरीसृपाः त्वया विलोकितः सौरे
दैन्यमाशु व्रजन्ति च ब्रह्मा शक्रो यमश्चैव ऋषयः सप्त तारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः देशानगरग्रामाश्च दीपाश्चैवाद्रयस्तथा रौद्रदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात् प्रसादं कुरु मे सौरे वरार्थेऽहं तवाश्रितः सौरे क्षमक्ष्वापराधं सर्वभूतहिताय च। अथ श्री राहु कवचम्। अस्य श्री राहु कवच स्तोत्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राहुर्देवता रामबीजं नमः शक्तिः स्वाहा कीलकं राहुप्रीत्यर्थे जपे विनियोगः। ध्यानम्। राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं भक्तानामभयप्रदम्। अथ कवचम्। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियवृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। अथ श्री केतु कवचम्। अस्य श्री केतु कवच स्तोत्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः
केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुप्रीत्यर्थे जपे विनियोगः। ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम् अथ कवचम् चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतोः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री केतु स्तोत्रम्। अस्य श्री केतु स्तोत्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता श्रीकेतुग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारदः सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायेत् केतुं वरप्रदं ब्रह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्राधारी प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयतो भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च
रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरित्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधाम निलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतेर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। श्री शनि राहु केतु पुरुषोत्तम देवार्पणमस्तु। अथ श्री शनि कवच। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शाम्बीजां वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडापरिहारार्थे जपे विनियोगः करन्यासः शाम् अङ्गुष्ठाभ्यां नमः सीं तर्जनीभ्यां नमः शूं मध्यमाभ्यां नमः शैं अनामिकाभ्यां नमः सौं कनिष्ठिकाभ्यां नमः शः करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः शां हृदयाय नमः सीं शिरसे स्वाहा शूं शिखायै वषट् शैं कवचाय हों सौं नेत्रत्रयाय वषट् शः अस्त्राय फट् ध्यानम् चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं
कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमाम्। अथ कवचं शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री दशरथ कृतं शनि स्तोत्रम्। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमो नीलमयूखाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषगात्राय स्थूलरोमाय वै नमः नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः नमः कालाग्निरूपाय कृतान्तक नमोऽस्तु ते नमस्ते कोटराक्षाय दुरनिरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदायक अधोदृष्टे नमस्तुभ्यं वपुः श्याम नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्ययोगरताय च नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च पशुपक्षीसरीसृपाः त्वया विलोकितः सौरे दैन्यमाशु व्रजन्ति च ब्रह्मा शक्रो यमश्चैव ऋषयः सप्ततारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः देशानगरग्रामाश्च दीपाश्चैवाद्रयस्तथा रौद्रदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात् प्रसादं कुरु मे सौरे वरार्थेऽहं तवाश्रितः सौरे क्षमक्ष्वापराधं सर्वभूतहिताय च। अथ श्री राहु कवचम्। अस्य श्री राहु कवच स्तोत्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राहुर्देवता रामबीजं नमः शक्तिः स्वाहा कीलकं राहुप्रीत्यर्थे जपे विनियोगः। ध्यानम् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं भक्तानामभयप्रदं
अथ कवचम् नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेषु भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियवृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकाम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। अथ श्री केतु कवचम्। अस्य श्री केतु कवच स्तोत्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुप्रीत्यर्थे जपे विनियोगः। ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम्। अथ कवचम् चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतोः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः
य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री केतु स्तोत्रम्। अस्य श्री केतुस्तोत्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। केतुर्देवता श्रीकेतुग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारदः सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायेत् केतुं वरप्रदम्। ब्रह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्राधारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयतो भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरित्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं
संसारार्णवतारकम् नमामि माधवं देवं सर्वलोकैकनायकम् यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नाम स्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति श्री शनि राहु केतु पुरुषोत्तम देवार्पणमस्तु। अथ श्री शनि कवच। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शाम्बीजां वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडापरिहारार्थे जपे विनियोगः करन्यासः शाम् अंगुष्ठाभ्यां नमः श्रीं तर्जनीभ्यां नमः शूं मध्यमाभ्यां नमः शैं अनामिकाभ्यां नमः शौं कनिष्ठिकाभ्यां नमः शः करतलकरपृष्ठाभ्यां नमः अंगन्यासः शां हृदयाय नमः श्रीं शिरसे स्वाहा शूं शिखायै वषट् शैं कवचाय हों शौं नेत्रत्रयाय वषट् शः अस्त्राय फट् ध्यानम् चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम् शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री दशरथकृतं शनि स्तोत्रम्। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच
नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमो नीलमयूखाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषगात्राय स्थूलरोमाय वै नमः नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः नमः कालाग्निरूपाय कृतान्तक नमोस्तुते नमस्ते कोटराक्षाय दुरनिरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोस्तुते सूर्यपुत्र नमस्तेस्तु भास्करे भयदायक अधोदृष्टे नमस्तुभ्यं वपुः श्याम नमोस्तुते नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्ययोगरताय च नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च पशुपक्षीसरीसृपाः त्वया विलोकितः सौरे दैन्यमाशु व्रजन्ति च ब्रह्मा शक्रो यमश्चैव ऋषयः सप्ततारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः देशानगरग्रामाश्च दीपाश्चैवाद्रयस्तथा रौद्रदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात् प्रसादं कुरु मे सौरे वरार्थेऽहं तवाश्रितः सौरे क्षमक्ष्वापराधं सर्वभूतहिताय च अथ श्री राहु कवचम् अस्य श्री राहु कवच स्तोत्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राहुर्देवता रामबीजं नमः शक्तिः स्वाहा कीलकं राहुप्रीत्यर्थे जपे विनियोगः ध्यानम् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं भक्तानामभयप्रदम् अथ कवचम् नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियवृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात् अथ श्री राहु स्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः
त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकाम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम अथ श्री केतु कवचम् अस्य श्री केतु कवच स्तोत्रस्य त्र्यंबक ऋषिः अनुष्टुप् केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुप्रीत्यर्थे जपे विनियोगः ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम् अथ कवचम् चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतोः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत् अथ श्री केतु स्तोत्रम् अस्य श्री केतु स्तोत्रस्य वामदेव ऋषिः अनुष्टुप् केतुर्देवता श्री केतुग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारदः सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः
पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम 12 स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुख्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायेत् केतुं वरप्रदं ब्रह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्राधारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयतो भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरित्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधाम निलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतेर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धोरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामिमां देहि मे कमलाकान्तो सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नाम स्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै
पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। श्री शनि राहु केतु पुरुषोत्तम देवार्पणमस्तु। अथ श्री शनि कवच। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृत पीडापरिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः। शीं तर्जनीभ्यां नमः। शूं मध्यमाभ्यां नमः। शैं अनामिकाभ्यां नमः। शौं कनिष्ठिकाभ्यां नमः। शः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः। शीं शिरसे स्वाहा। शूं शिखायै वषट्। शैं कवचाय हों। शौं नेत्रत्रयाय वषट्। शः अस्त्राय फट्। ध्यानम्। चतुर्भुजं शनिं देवं चापतूणीकृपाणकं वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचम्। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः। कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः। भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु ऊरू मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः। गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। अथ श्री दशरथकृतं शनि स्तोत्रम्। ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथः स्तोत्रं सौरेरिदमथाकरोत्। दशरथ उवाच नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमो नीलमयूखाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयानक नमः परुषगात्राय स्थूलरोमाय वै नमः। नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः। नमः कालाग्निरूपाय कृतान्तक नमोऽस्तु ते। नमस्ते कोटराक्षाय दुरनिरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय करालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदायक अधोदृष्टे नमस्तुभ्यं वपुः श्याम नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमो नमः। तपसा दग्धदेहाय नित्ययोगरताय च नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे
तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च पशुपक्षी सरीसृपाः त्वया विलोकितः सौरे दैन्यमाशु व्रजन्ति च ब्रह्मा शक्रो यमश्चैव ऋषयः सप्त तारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः देशानगरग्रामाश्च दीपाश्चैवाद्रयस्तथा रौद्रदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात् प्रसादं कुरु मे सौरे वरार्थेऽहं तवाश्रितः सौरे क्षमक्ष्वापराधं सर्वभूतहिताय च। अथ श्री राहु कवचम्। अस्य श्री राहु कवच स्तोत्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राहुर्देवता रामबीजं नमः शक्तिः स्वाहा कीलकं राहुप्रीत्यर्थे जपे विनियोगः। ध्यान राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं भक्तानामभयप्रदम्। अथ कवचम्। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियवृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः
अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु कवचम्। अस्य श्री केतु कवच स्तोत्रस्य त्र्यंबक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुप्रीत्यर्थे जपे विनियोगः। ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम्। अथ कवचम् चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभस् चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतोः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री केतु स्तोत्रम्। अस्य श्री केतु स्तोत्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता श्रीकेतुग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारदः सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायेत् केतुं वरप्रदम्। ब्रह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनां केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्राधारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयतो भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म
व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरित्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधाम निलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं। नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतेर्नित्यं नश्यन्ति व्याधिसङ्कटा। तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं। रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह। कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं। त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम्। अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि। कामक्रोधभयाद्धोरात् पाहि मां पुरुषोत्तम। भवबन्धविनिर्मुक्तिं भक्तिं चाचलामिमां देहि मे कमलाकान्त सर्वपापप्रणाशन। यत्र यत्र स्थितो भक्तस्त्वन्नाम स्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः। इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। श्री शनि राहु केतु पुरुषोत्तम देवार्पणमस्तु।